करकमलसङ्कोचशशिभिः तरूणां दिव्यानाम् असतैव ते चण्डिचरणौ फलानि स्वस्येभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्राम् श्रियमनिशमन्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दं सौन्दर्यमकसुभगे यातु चरणे निमज्जन्मज्जीवः कर्णचरणशरणताम् पदन्यासक्रीडेखेलम् भवनकलहं सा न जहति अधस्तेषां शिक्षां सुखगचक्षाणं चरणकमलं चारुचरिते कदासे मन्त्रत्वं दुहिन हरिरुद्रेश्वरभृतः श्रीहस्तच्छाया घटितकमलप्रच्छदपटः त्वदीयानां भासां प्रतिपदलरागारुणतया शरीरे शृङ्गारो रसैव वृषां दोटिकुलुकम् अराळाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषापाचित्ते वृषदुपरशोभाकुञ्जतटे मध्ये ऋतुर्णसिचारो विषये जगद्भ्रातुं शम्भो जयति करुणा काचिदरुणा कलङ्कः कसूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतः स्वभो